अजायमानो बहुधा विजायते तस्य वीरः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देव्यभ्य आतपदि यो देवानां पुरोहितः पूर्वो यो देव्यभ्यो जानः नमोऽर्काय ब्रह्मये ब्रह्मं जनयन्तः देवा अग्रे ततः ब्रुवन् यस्वैवं ब्रह्मणो विद्यात् तस्य देव असन्मते ईश्वरे लक्ष्मी च पदन्यौ अहोरात्रे पार्श्वे नक्षत्रनिरूपम् अश्विनौ व्याप्तम् इष्टं मनुष्याणाम् अमुं मनुष्याणां सर्वं मनुष्याणाम् ॐ शान्ति शान्ति शान्ति। परमा कृष्ण सच्चिदानंद विग्रह अनादिरादि गोविंद सर्वकारण कारणम् चिंतामणि प्रकर संभृसुकल्पवृक्ष लक्षावृधेषु सुरभिरभिपालयन्तम् लक्ष्मी सहस्रसदसंद्रमसेभ्यमानम् गोविन्दमादिपुरुषं तमहं भजामि वेणुं वनन्दमरविन्दतलायताक्षम् बर्हार्वदं समश्रिताम्बुधसुन्दराङ्गम् गन्धर्वकोटिकमनीयविशेषशोभम् गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रकलसद्वनमाल्यवं श्री रत्नाङ्गदं प्रणयकेलिकलाविलासम् श्यामं त्रिभङ्गललितं नियतप्रकाशम् गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति धिरं जगन्ति आनन्दचिन्मय सदुज्जल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदुर्लभमदुर्लभमात्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि पन्दास्तुतोनिसदवत्सरसम्भ्रमम्यो वायोरथापि मनसो मुनिपुङ्गवाणां सोऽभ्यस्ते यत्प्रपतचिम्न्यविचिन्त्यततुरे गोविन्दमादिपुरुषं तमहं भजामि एको विधौ रसयतुं जगदण्डकोटिं यच्चक्तिरस्ति जगदण्डचयादरन्तः अण्डाधरस्थपरमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि तत्पादपादुदयो मनुजातदैव सम्भ्राम्य रूपमहिमासनयानभूषा सूक्ष्मेर्यमेव निगमप्रकैस्तुभन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्महता प्रभिताभिताभिर्यमेव निजरूपतया कलाभि गोलोकयेव निरवत्तकिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनचुरितभक्तिविलोचनेन कन्दस्तथैव हृदयेषु विलोदयन्ति यं श्यामसुन्दरमचिन्तय गुणस्वरूपम् गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिसुकलानियमेन तिष्ठन् नानावतारमधरोद्भुवनेषु किन्तु कृष्णा स्वयं समभवत्परमं पुमान्यो गोविन्दमादिपुरुषं तमहं भजामि यस्या प्रभा प्रभवतो जगतन्नकोटिं कोटिस्वशेषवसुधादिविभूतिभिन्नं तद्ब्रह्म निश्चलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि यस्य जगखण्डसथानि सूदे त्रैपुण्यतद्विषयवेदविदायमाना तत्त्वाबलं विपरसत्त्वं विशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्महस्तामदयाः मनसो यः प्राणिनां प्रतिबलं स्मरतानुपेद्या लीलायुधेन भुवनानि जयत्सहस्रं
गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि निजधाम्नि तलेस्य तस्य देवी महेश हरिधांसु ततेषु तेषु ते ते प्रभावनिशयविशान्तयेन गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थितिप्रलयसाधनशक्तिरेका चायेव यस्य भुवनानि बिभर्ति दुग्धा इच्छानुरूपमपि यस्य सते सतेसा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा सति विहारविशेषयोगात् सञ्जायते न हि तदा प्रकटस्ति हेतो यगसम्भुरामपि तथा समुभयकार्यात् गोविन्दमादिपुरुषं तमहं भजामि एवैदसान्तरमभ्युपेत्य जीवायते विबुधेषु समानधर्मा यत्साधु एव विविधया विभाति गोविन्दमादिपुरुषं तमहं भजामि यः कारणार्ववजले भजति स्मयोगा निस्तारमनन्तजगदण्डसरोमकूपा आधारशक्तिमवगम्य परां स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिक्वसितकालमदावलम्ब्य जीवन्ति लोमविरजा जगतण्डनादा विष्णुर्महान्तगैरकलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि पाप्मानिजात्मसगलेषु निधेषु तेजः पुण्यं प्रियप्रकयददाति तत्त्वतत्र ब्रह्मा येष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनीताय कुम्भा वन्दे प्रमाणसमये स गणाधिराजा विघ्नान् विहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्महीकरणममृतमस्तुजस्य कालात् सता मम मनसे जगत्त्रयाणि यस्मात् भवन्ति विभवन्ति विसन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरे सतविदासजलक्षमाणा राजा समस्तसुरमूर्तिरसेषु तेषा यज्ञायप्रमदितं मृदकालचक्रौ गोविन्दमादिपुरुषं तमहं भजामि धर्मोदपावनिजयस्य जयस्य भांसि ब्रह्मादिकीरपदवापदयस्य जीवा यत्तत्तमात्रविभवप्रकटप्रभावा गोविन्दमादिपुरुषं तमहं भजामि यस्मिन्द्रकोपमहुरेन्द्रमहुस्वकर्मा बन्धानुरूपबलभाजनमादनोति कर्माणि निर्दयितकिञ्चितभक्तिभाजां गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसजयप्रणयातिभीति वात्सल्यमोहगुरुधौरवसेव्यपावै सञ्चिन्त्यतस्य तरुतं तनुरापुर्येते गोविन्दमादिपुरुषं तमहं भजामि प्रियकान्ता कान्ता परमपुरुषा कल्पतरो कृमा भूमि चिन्तामणि घनमयी भोयममृतं सदा गानं नाट्यं गमनवीभं श्रीप्रियसखी चिदानन्दं ज्योति परमभि तथा वाचमभि जयत्रासिरवधि सुरधि सुरवीयस्य सुमहा निमेषार्धाख्यो वा व्रजति नहि यत्रापि समये भजन् वेदद्दीपं तमहमिदं भूलोकमिदयं विदन्तस्तच्छन्दच्चिति विरलचारकटिपये ईश्वरा परमा कृष्णा सच्चिदानन्दविग्रहा गोविन्द सर्वकारणकारणं हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे। श्री श्री ब्रह्मसंहिता की जय। राम राम हरे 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 कृष्णा हरे
Krishna Krishna Hare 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 Rama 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 Hare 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 Krishna Sita Ram Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna Rama Rama Hare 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 Krishna Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Rama Hare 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 Krishna Hare Bol Jai Hare Krishna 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 Hare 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 Rama Rama Hare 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 Krishna Sound Hare Krishna Lakshman Hare Krishna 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 Hare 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 Rama Rama Hare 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 Krishna Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna Krishna Hare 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 Rama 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 Hare Hare
Krishna Hare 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 Rama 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 Hare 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 Krishna Mataji को नल्ला पानी ना पड़ाला Hare Krishna Hare Krishna Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna Krishna Sattama Hare Krishna Krishna Hare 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 Rama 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 Hare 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 Krishna Prabhu Hare Krishna Jensala Mare Hare Krishna Hare Krishna Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna Hare Krishna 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 Hare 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 Ram Ram Hare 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 Krishna Hare Krishna Krishna Hare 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 Ram Ram Hare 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 Krishna Hare Krishna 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 Hare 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 Ram Ram Hare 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 Krishna Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna Hare Krishna Krishna Hare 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 Rama Ram Hare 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 Krishna Krishna Hare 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 Ram Ram Hare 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 Krishna Hare Krishna Krishna Hare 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 Ram Ram Hare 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 Krishna Hare Krishna Krishna Hare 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 Ram Ram Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Rama
Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna.